Hari Om Namaste. Let us chant Srimad Bhagavad Gita, 3rd chapter, Karma Yoga, Shlokas 17 and 18. Yastvatma ratireva syad atma triptascha manavaha atmanyevacha santushtaha tasya karyam na vidyate naiva tasya kritenarthaha नाकृतेनेह कश्चन न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः यस्त्वात्मरतिरेव स्याद् आत्मतृप्तश्च मानवः आत्मन्येव च सन्तुष्टः तस्य कार्यं न विद्यते नैव तस्य कृतेनार्थः न कृतेनेह कश्चन न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः हरिः ओम्।